श्रीलक्ष्मीद्वादसनामस्तोत्रं श्रीदेवी प्रथमं नाम द्वितीयममृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं लोकसुन्दरी पञ्चमं विष्णुपत्नी च षष्ठं स्यात् वैष्णवी तथा सप्ततं तु वरारोहा अष्टमं हरिवल्लभा नवमं शार्ङ्गिणी प्रोक्ता दशमं देवदेविका तु लक्ष्मी स्यात् द्वादशं श्रीहरिप्रिया द्वादशैतानि नामानि त्रिसन्ध्यं यः पटेन्नर आयुरारोग्यमैश्वर्यं तस्य पुण्यफलप्रदं द्विमासं सर्वकार्याणि षण्मासं राज्यमेव च संवत्सरं तु पूजायाः श्रीलक्ष्म्याः पूज्य एव लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपां कुरां श्रीमन्मन्दकटाक्षलब्धविभव त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्